मम नाम श्रव्या, अहं तृतीय कक्षायां पठामि। अहं पश्चिम महाराष्ट्रस्य बालकेन्द्रस्य छात्रा। अद्य कालिदास आराधना पर्वः। कालिदासः अस्माकं देशस्य महाकविः, सः वरकविः, कविकुलगुरु इति प्रसिद्धः। तस्य काव्येषु उज्जयिन्याः वर्णनम् अधिकं दृश्यते, अतः तस्य जन्मस्थलं उज्जयिनी स्यात् इति अभिप्रायः अस्ति। कालिदासः रघुवंशं, कुमारसंभवम् इति महाकाव्यद्वयं, ऋतुसंहारं, मेघदूतम् इति खण्डकाव्यद्वयं, मालविकाग्निमित्रं, विक्रमोर्वशीयम्, अभिज्ञानशाकुन्तलम् इति नाटकत्रयं च लिखितवान्। कवित्वं, शास्त्रज्ञानं, लोकानुभवः एतेषां त्रयाणाम् अपि सुन्दरः समन्वयः कालिदासस्य कृतिषु दृश्यते। भारतीयानाम् उत्कृष्टा जीवनपरम्परा अपि तासु प्रतिबिम्बिता अस्ति। अत्यन्तसमुचितायाः उपमायाः निबन्धने कालिदासः अतीव निपुणः। उपमा कालिदासस्य इति उक्तिः तु सुप्रसिद्धा एव, न केवलं संस्कृतसाहित्यम् अपि तु भारत